संकष्टहरणं गणेशाष्टकम् हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः। ओम अस्य श्री सिद्धि लक्ष्मी गणपति स्तोत्रमाला मंत्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता। ओम गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथ सिद्ध्यर्थे श्री सिद्ध लक्ष्मी गणपति प्रीत्यर्थे जपे विनियोगः। विघ्नेशं परमं परात्परतरं सिन्दूर सर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ओम ओम ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयम् तुं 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मंत्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रं मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषडकं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत्
तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय। श्रीसूर्यकवचस्तोत्र। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्वीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः। ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता। ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्रीसिद्धलक्ष्मी गणपतिप्रीत्यर्थे जपे विनियोगः। विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं
वाष्वतेजश्चतुस्रम् मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य सेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय श्रीसूर्यकवचस्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्वीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्रीसिद्धलक्ष्मी गणपतिप्रीत्यर्थे जपे विनियोगः विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम्
ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीना शुद्धम विघ्नेश बीजं शशिकरसदृशं योगिनां ध्यानगम्यं डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं तेयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषडकं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य सेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय श्रीसूर्यकवचस्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्वीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्रीसिद्धलक्ष्मी गणपतिप्रीत्यर्थे जपे विनियोगः विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितम्
ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम्। योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयम्। तुं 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं। लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीना शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम्। डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रम् मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य सेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसया। श्रीसूर्यकवचस्तोत्रम् याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्वीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः
सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां। पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः। ॐ अस्य श्री सिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता। ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्री सिद्धलक्ष्मी गणपति प्रीत्यर्थे जपे विनियोगः। विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितम् ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम्। योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयम्। तुं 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम्। ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम्। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रम् मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे। अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे। राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः। पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत्
तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय। श्रीसूर्यकवचस्तोत्र। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्गीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः। ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता। ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्रीसिद्धलक्ष्मी गणपतिप्रीत्यर्थे जपे विनियोगः। विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रं यस्योर्ध्वं शुद्धरेखा वसुदलकमलं
वाष्वतेजश्चतुस्रम् मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य सेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय श्रीसूर्यकवचस्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्री सिद्धलक्ष्मी गणपति प्रीत्यर्थे जपे विनियोगः विघ्नेशं परमं परात्परतरं सिन्दूर सर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालं
ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनाम् शुद्धम विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं तेयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमाधारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रम् मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय श्रीसूर्यकवचस्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे तद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः ॐ अस्य श्रीसिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथसिद्ध्यर्थे श्रीसिद्धलक्ष्मी गणपतिप्रीत्यर्थे जपे विनियोगः विघ्नेशं परमं परात्परतरं सिन्दूरसर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितम्
ध्यायेद्विघ्न विनाशनम सुखकरम गौरीसुतं तं नमः। ओम ओम ओंकार रूपम त्र्यहमिति च परम यत्स्वरूपम तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डम् क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयम् तुं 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 तुंगरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम् ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौं लौं लौंकारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनाम् शुद्धम विघ्नेश बीजं शशिकरसदृशं योगिनां ध्यानगम्यम् डम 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रम् मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषडगं षण्डंशे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य सेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे राजानस्तस्य भृत्या इव युवकुलं दासवत्सर्वदास्ति लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत् तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसया श्रीसूर्यकवचस्तोत्रम् याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्वीरयेत् शिरो मे भास्करः पातु ललाटं मे तद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः
सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। हरतु कुलगणेशो विघ्नसङ्घानशेषान् नयतु कुलसपर्यापूर्णतां साधकानां। पिबतु बटुकनाथः शोणितं निन्दकानां दिशतु सकलकामान् कौलिकानां गणेशः। ॐ अस्य श्री सिद्धिलक्ष्मी गणपतिस्तोत्रमाला मन्त्रस्य गणकऋषिः गायत्री छन्दः लक्ष्मी गणपतिर्देवता। ॐ गं बीजं ह्रीं शक्तिः क्लीं कीलकं मम सर्वं मनोरथ सिद्ध्यर्थे श्री सिद्धलक्ष्मी गणपति प्रीत्यर्थे जपे विनियोगः। विघ्नेशं परमं परात्परतरं सिन्दूर सर्वाङ्कितं मुक्ताविद्रुमहेमभूषणयुतं मन्दारमालार्चितम् आनन्दं च मनोहरं शुभकरं पाशाङ्कुशैः शोभितं ध्यायेद्विघ्नविनाशनं सुखकरं गौरीसुतं तं नमः। ॐ ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम्। योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डम् क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वा निषेव्य धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धि द्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिदल्लोलमत्तालिमालम्। ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम्। श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनाम् शुद्धम विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम्। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशम्। यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत्सर्वयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तेष्ट ठट ठट सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षड्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाष्वतेजश्चतुस्रम् मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषडकं षण्डंशे। अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्यजाल्यकपालम् तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुत विलसद् गीतवादित्रनादे। राजानस्तस्य भृत्या इव युवकुलं दासवत् सर्वदास्ति। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोकाः। पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो। यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। गणेशस्तोत्रमिदं पुण्यं प्रातरुत्थाय यः पठेत्
तस्य सर्वाणि कार्याणि सिद्धिं यान्ति यशंसय। श्री सूर्यकवच स्तोत्र। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुद्गीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घरमघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।